वरुणकुम्भफलं कृत्य ॐ ब्रह्मदज्ञानं प्रथमं पुरस्ताद् तुषेपदसुरुजो वेनावः प्रबुद्ध्या वमा अस्य विष्टाः हदक्षयो निमतदच्च विवः नागे सुवर्णमुपयत्पदन्तं मृताभेनन्दो अप्यदग्धसुक्ष्वा हिरण्यवक्षं वरुणस्य यूतं यमस्य योनिं सकलं पुरण्या आप्यायस्व समेषते विश्वदस्वामविष्टियं भवाबाधस्य सङ्गते या रुद्राक्षय्यास्य वोषधीशयो रुद्रा विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु विदं विष्णु विदक्रमे त्रेतानि दते पदम् अवोढवस्य भागं सरे इन्द्रं विश्वाभिपदं समुद्रं रजितं मृतः अधीतवनं रतीनां वादानागं सत्पतिं पद आपो वा कृतकं सर्वं विश्वाभूतान्याप प्राणावापदवापोन्नमापो मृतमाप सम्राडापो विराडाप स्वराडाप छन्दागस्यापो ज्योतिगस्यापो हिदेगस्याप सत्यमाप सर्वा देवताः भोभोर्भवस्सु वराभवो कोर्चाग्रैराक्षसान् घोरान् सिद्धिकर्मवियाजिनः त्वामर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मणे पुच्छराजसमद्बोधा साकाया वल्लभद्भुतः अस्मान् कुम्भे समर्पयामि सर्वभावानुत्तये नारिकेलसमद्बोध त्रेत्रादिसंवता सकया दुरिदं सर्वं पापं पीठान्तमेनुषा सकरत्नानिवासुविदापकः त्वम्बालं चित्रमे मरे मम्मे वर्णस्वदेकमं मत्यातुमदया त्वामवत्तदातके तत्त्वायामि ब्रह्मणावन्तमानत्तदादात्यैकतमानालविर्पिके अगेणमानावरणेकबोद्धुर्डकं समानः प्रमोषेगे ॐ भोर्भवस्वरम् अस्मिन् कुम्भे सकलतीर्थात्महं येषु कुम्भेषु सकलतीर्थात्मकं श्रीवर्णं ध्यायामि आवाहयामि गणानां वा गणपतिं भवामहे कविं कवीनामभवस्तवत्तमा राजं ब्रह्मणत्पराण जन्मनोदवेशे ददातन ॐ भोर्भवस्वरम् कुम्भे वल्लभाशक्ति महागणपतिं ध्यायामि आवाहयामि त्र्यम्बकं यजामहे सुगन्धे पुष्टिवर्धन उर्वार्गमिव वन्दना नृत्यार्वक्षे यमामृताद् गौरेमिमाय सलिलानि दक्षत्येकपदे द्विपदे चतुष्पदे अष्टापदे नवपदे नवपदे सहस्राहार्जनापरमे व्योमन् ॐ भोर्भवस्वरम् अस्मिन् कुम्भे स्वयंवरा पार्वती गौरी रुद्रं ध्यायामि आवाहयामि ॐ सहस्रतेरषा पुरुषः सहस्राराजद्रवाद अपोमिं विश्वतो भृत्वा अद्यतिर्दत्तसाङ्गुलं हिरण्यवर्णां हरणीं सुवर्णरजत्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ॐ भोर्भवस्वरम् अस्मिन् कुम्भे लक्ष्मीनारायणं ध्यायामि आवाहयामि हिरण्यगर्भसमवर्तदाग्रे भूतस्य जातपतिरेकासीत् अदाधारपृथिवीन्द्यामुदेमां कस्मै देवाय हविषा विदेम प्रणो देवे सरस्वती वाजेवेर्वाजिनीवती दीनाविद्यपदो ॐ भोर्भवस्वरम् अस्मिन् कुम्भे वाणी हिरण्यगर्भं ध्यायामि आवाहयामि क्षेत्रस्य पतिना वेगं कृतेनैव दयामसे गावस्वं पोषयित्वासमापडादीदसे ॐ भोर्भवस्वरम् अस्मिन् कुम्भे क्षेत्रपालकं ध्यायामि आवाहयामि यदयन्त्रपयामि ततो नो अभयं कृते वहं सत्यतपदन्नभूतके विद्विषोऽमृतोदके वत्तिदावितत्पतिर्वृत्रः कृतोपचे तुषेन्द्रपुरये तुनस्वत्तिदा अभयङ्करः ॐ भोर्भवस्वरम् अस्मिन् कुम्भे इन्द्रादि अभयङ्करं ध्यायामि आवाहयामि ॐ जातवेदसे सनवाम सोममराति यतोऽनतगादिवेदः स्तनः पर्षदति दुर्गाणि विश्वानावे वसन्तं तरिदात्यग्निः ॐ भोर्भवस्वरम् अस्मिन् कुम्भे दुर्गा परमेश्वरीं ध्यायामि आवाहयामि ॐ वास्तोष्पदे प्रैजाने यस्मान् सा वेसोऽनमीव भवानः इत्येमहे द्विपदि सन्नयेति द्विपदे सञ्चतुष्पदे ॐ भोर्भवस्वरम् अस्मिन् कुम्भे वास्तुपुरुषं ध्यायामि आवाहयामि रोमाग्ने वागिनकं सन्तपदा वागं जगीर्षते अवागमग्ने तं गुरुमामग्ने वागिनं गुरु ॐ भोर्भवस्वरम् अस्मिन् कुम्भे भाग्यदेवतां श्रीमहालक्ष्मीं ध्यायामि आवाहयामि ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय पराय परमपुरुषाय परमात्मने परकर्म मन्त्र यन्त्र तन्त्र औषध हस्त्र शस्त्राणि शकं वर नृत्यार्मोचे मोचय ॐ नमो भगवते महासुदर्शनाय नेत्रे ज्वालापरीताय सर्वदर्शोपनहराय ब्रह्मणे परञ्ज्योतिषे नमो नमः ॐ भोर्भवस्वरम् अस्मिन् कुम्भे विजयवल्ली समेत महासुदर्शनं ध्यायामि आवाहयामि ॐ मा सत्येन रजसा वर्तमानो निवेशयन् नमृतं वर्त्यं च हिरण्येन सवितारतेन देवो यादिभुवना उपस्यन् अग्निन्दोदं वृणीमहे होतारं